यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थ मूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् <Sans> यस्य वक्त्राुतिम् पाठयन्तम् प्रतिष्ठानपुर्या सुधी सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णं चतुर्वेदतन्त्रेतिहासादिपूर्णं समाधिस्थमूर्तिम् समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् पण्ढरीनाथ पादाब्जभूङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणी तीरभूमौ वसन्तं महेन्द्रा मूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थ मूर्तिं भजे ज्ञानदेवम् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै, वै। कृतिर्निर्मितायेन च प्राकृतोक्त्या

चिराभ्याससंयोगसिद्धेर्बलाढ्यो बृहद्व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्रकुड्यागतं व्रीतगर्वः निरीक्षाग्रकूड्यागतं गर्वः समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् क्वचित् तीर्थयात्रामिषेणेति ती नीत्वा, ती नीत्वा। स्वसंवेद्यतत्त्वं न जानासि विष्णोः जाना विष्णो। ततः प्रेषितः नाम देव ततः प्रेषितः खेचरन् नामूर्ति समाधिस्थमूर्तिं भज ज्ञानदेवं समाधिस्थमूर्तिं भज ज्ञानदेवम् जीवोद्धराथावतारम् जीवो कलाङ्काङ्कतेजोऽधिकामोदिवक्त्रम् खलानिशवादापनोदार्हदीक्षम् खलानीशवादापनोदार्हदीक्षम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् स्थम् पदाम् भोजते जस्फुरदिक्प्रदेशम् भो विधीन्द्रादिदेवैः सदा स्तूयमानम् विधीन्द्रादिदेवैः सदा स्तूयमानम् समाधिस्थमूर्तिम्